श्रीभैरव तीक्ष्णद्रष्टकालभैरवाष्टकम्। यं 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 यक्षरूपं दशदिशविदितं भूमिकम्पायमानं सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चन्द्रबिम्बं दं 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 दीर्घकायं विकृतनखमुखं चोर्धरोमङ्करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालं रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालं घं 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 घोषघोषं गगगगघटितं गर्जरं घोरनादं कं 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 कालपाशं दृकदृकदृकितं ज्वालितं कामदाहं तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालं लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालं धुं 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपं रुं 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 रुण्डमालं रवितमनियतं ताम्रनेत्रं करालं नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालं वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तं खं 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 खड्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपं चं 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 चलित्वा चल चल चलित्ताच्चालितं भूमिचक्रं मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालं शं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजं मं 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 महान्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यं यं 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 भूतनाथं किलिकिलिकिलितं बालकेलीप्रदानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालं खं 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 खड्गभेदं विषममृतमयं कालकालं करालं क्षं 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 क्षिप्रवेगं दहदहदहनं तप्तसन्दीप्यमानं हं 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 कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पं वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालं सं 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 सिद्धियोगं सकलगुणमुखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐं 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 ऐश्वर्यनादं सततभयहरं पूर्वदेवस्वरूपं रं रं रौं रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालं हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासं नं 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 नेत्ररूपं शिरमुकुटजटाबन्धबन्धाग्रहस्तं टं टं ठङ्कारनादं त्रिदशलटलटं कामगर्वापहारं बुं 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 भूतनादं प्रणमत सततं भैरवं क्षेत्रपालम् इत्येवं कामयुक्तं प्रवडतिनियतं भैरवस्याष्टकं यो निर्विघ्नं दुःखनाशं सुरभयहरणं ढाकिनी शाकिनीनां नश्येद्दिव्याघ्रसर्पौ हुतवः सलिले राजशंसस्य शून्यं सर्वा नश्यन्ति दूरं विपदयति वृषं चिन्तनात्वर्यसिद्धिं भैरवस्याष्टकमिदं षाण्मासं यः पठेन्नरः स याति परमं स्थानं यत्र देवो महेश्वरः। सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं। नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालकाली कालिका प्रेमलोलं करालं नमो भैरवं काशिका क्षेत्रपालम् इति तीक्ष्णद्रष्टकालभैरवाष्टकम्।